श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् द्विपञ्चाशः सर्गः। अनुचरैः प्रापितां नावमारुरुक्षुं रामं किं ते भूयः करवाणीत्यर्थयमानं गुहं रामो राजानुवर्तने न्ययुङ्क्त वनेऽप्यनुचरत् अनुचरत्यमर्त्यमानं सुमन्त्रं निविवर्तयीषु रामः सहेतूपन्यासं तत्समर्थ्य न्यवर्तयत। आज्ञापितगुहोपनीतवटक्षीरेण निर्वर्तितजटाजूटास्ते नामवारुः प्राप्तमद्या सीता गङ्गां प्रार्थयत। प्रतीरमवतीर्णास्ते सायं कस्यचित् तरोर्मूलम् आमासयदुः। प्रभातायां तु शर्वर्यां पृथुवृक्षा महायशाः उवाच रामसौमित्रिं लक्ष्मणं शुभलक्षणम् भास्करोदयकालोऽसौ गता भगवती तिष्णीषा असौ सुकृष्णो विहगः कोकिलस्तातः कूजति बर्हिणानां च निर्घोषः श्रूयते न दतां वने तराम जानवीं सौम्य शीघ्रगां सागरङ्गमाम्। विज्ञाय रामस्य वचः सौमित्रिर्मित्रनन्दनः गुहमामन्त्र्य सूतं च सोत्तिष्ठद् भ्रातृरग्रतः। तु रामस्य वचनं निशम्य प्रतिगृह्य च स्थपति तूर्णमाहूय सचिवानिदमब्रवीत् अस्य वाहनसंयुक्तां कर्णग्राहवतीं शुभां सुप्रतारां दृढां तीर्थे शीघ्रं तावमुपाहर नावमुपाहर तं निशम्य गुहादेशं गुद्यमान्यो गतो महान्। उपेह्य रुचिरां नावं गुहाय प्रत्यवेदयत् ततः स प्राञ्जलिर्भूत्वा गुहो राघवमब्रवीत् उपस्थितेयं नैर्देव भूय किं करवाणि ते तवामरमुत प्रख्य तर्तुं सागरगामिनीं नौर्यं पुरुषव्याघ्र शीघ्रमारोह सुव्रत। अथोवाच महातेजा रामो गुहमिदं वचः कृतकामोऽस्मि भवता शीघ्रमारोप्यतामिति। ततः कलापान् सन्नह्य खड्गौ बद्ध्वा च धन्विनौ जग्मतुर्येण तां गङ्गां सीतया सह राघवौ राममेवं तु धर्मज्ञम् उपागत्य विनीतवद् किमहं करवाणीति सूतः प्राञ्जलिरब्रवीत्। ततो ब्रवीद् दाशरथिः सुमन्त्रं स्पृशन् करेणोत मदक्षिणेन सुमन्त्र शीघ्रं पुनरेव याहि राज्ञः सकाशे भव चाप्रमत्तः। निवर्तस्त्वेत्युवाच चैनमेतावद्धिकृतं मम रथं विहाय पद्भ्यां तु गमिष्यामो महावनम् आत्मानं त्वभ्यनुज्ञातम् अवेक्ष्यार्थः ससारथिः सुमन्त्रः पुरुषव्याघ्रमैक्ष्वाकमिदमब्रवीत्। नातिक्रान्तमिदं लोके पुरुषेणेह केनचित् तव सभ्रातृभार्यस्य वासः प्राकृतवद्वने न मन्ये ब्रह्मचर्ये वा स्वधीते वा फलोदयः माधवा जवयोर्वापि त्वां छेद्वयसनमागतम् सह राघव वैदेह्या भ्राता चैव वने वसन् त्वं गतिं प्राप्स्यसे वीर त्रिलोकांस्तु जयन्निव।
वयं खलु हता राम यत्त्वया ह्यपवञ्चिताः ह्युपवञ्चिताः कैकेय्या वशमेष्यामः पापाय दुःखभागिनः इति ब्रुवन्नात्मसनम् आत्मसम् समं सुमन्त्रः सारथिस्तथा दृष्ट्वा दूरगतं रामं दुःखार्थो रुरुदे चिरं ततस्तु विगने भाष्पे सूतम् स्पृष्टोदकं शुचिं रामस्तु मधुरं वाक्यं पुनः पुनरुवाचतम् इक्ष्वाकूनां त्वया तुल्यं सुहृदं नोपलक्षये यथा दशरथो राजा मां न शोचि तथा कुरु शोकोपहतचेताश्च वृद्धश्च जगति पतिः कामभारावसन्नश्च तस्मादेतद् ब्रवीमि ते यद्यथा ज्ञापयेत् कञ्चित् समहात्मा महीपतिः कैकेय्याः प्रियकामार्थं कार्यं तदविकाङ्क्षय एतदर्थं हि राजानि प्रशासति नराधिपाः यदेषां सर्वकृत्येषु मनो न प्रतिहन्यते यद्यथा स महाराजो कमधिगच्छति नालीकमधिगच्छति न च ताभ्यतिशोकेन सुमन्त्र कुरु तत्तथा अदृष्टदुःखं राजानं वृद्धमार्यं जितेन्द्रियं ब्रूयात्वम् अभिवाद्यैव मम हेतोरिदं वचः न चाहमनुशोचामि लक्ष्मणो न च शोचति अयोध्यायाश्च्युताश्चेति वने वत्स्यामहेति वा चतुर्दशसु वर्षेषु निवृत्तेषु पुनः पुनः लक्ष्मणं मां च सीतां च द्रक्ष्यसे शीघ्रमागतान् एवमुक्त्वा तु राजानं मातरं च सुमन्त्र मे अन्याश्च देवी सहिता कैकेयीं च पुनः पुनः आरोग्यं ब्रूहि कौसल्याम् अथ पादाभिवन्दनं सीताया ममचार्यस्य वचनाल्लक्ष्मणस्य च ब्रूयाश्चापि महाराजं भरतं क्षिप्रमानय आगतश्चापि भरतस्थाप्यो नृपमते पदे भरतं च परिष्वज्य यौवराज्येऽभिषिच्य च अस्मत्सन्तापजं दुःखं न त्वामभि भविष्यति भरतश्चापि वक्तव्यो यथा राजनिवर्तसे तथा मातृषु वर्तेथा सर्वास्वेवा विशेषतः यया च तव कैकेयी सुमित्रा च विशेषतः तथैव देवी कौसल्या मम माता विशेषतः तातस्य प्रियकामेन यौवराज्यमवेक्षत लोकयोरुभयोः शक्यं नित्यदा सुखमेदितुं निवर्तयमानो रामेण सुमन्त्रप्रतिबोधितः तत्सर्वं वचनं श्रुत्वा स्नेहात् काकुत्स्थमब्रवीत् यदहं नोपचारेण ब्रूया स्नेहात् स्नेहात् विक्लवं भक्तिमानिति तत्तावत् वाक्यं त्वं क्षन्तुमर्हसि कथं हि त्वद्विहीनोऽहं प्रतियास्यामि तां पुरीं तव तात वियोगेन पुत्रशोकात् तुरामिव स राममापि तामन्ये तावन्मे स राममापि तावन्मे रथं दृष्ट्वा तदा जनः विना रामं रथं दृष्ट्वा विदीर्येथापि सा पुरी दैन्यं हि नगरी गच्छेत् दृष्ट्वा शून्यमिमं रथं सूतावशेषं स्वं सैन्यं हतवीरमिवाहवे दूरेऽपि निवसन्तं त्वां मानसेनाग्रतस्थितं चिन्तयन्तोऽद्य नूनं त्वां निराहाराः कृता प्रजाः
दृष्टं तद्वै त्वया राम यादृशं त्वत्प्रवासने प्रजानां संकुलं वृत्तं त्वच्छोकल छोक क्लान्त चेतसाम् आर्तनादो हि यः पौरैर् उन्मुक्तस्त्वत्प्रवासने सरतं मां निशाम्येव कुर्युशतगुणं ततः अहं किं चापि वक्ष्यामि देवीं तव सुतो मया नीतोऽसौ मातुलकुलं सन्तापं मा कृता इति असत्यमपि नैवाहं भ्रूयां वचनमीदृशं कथमप्रियमेवाहं ब्रूयां सत्यमिदं वचः मम तावन्नियोगभास् भास्वत् बन्धुजनवाहिनः कथं रतं त्वया हीनं प्रवाह्यन्ति हयोत्तमाः तत्र शक्ष्याम्यहं गन्तुम् अयोध्यां त्वद्रुते नघ वनवासानुयानाय मामनुज्ञातुमर्हसि यदि मे याचमानस्य त्यागमेव करिष्यसि सरथोऽग्निं प्रवेक्ष्यामि त्यक्तमात्र इह त्वया भविष्यन्ति वने यानि तपोविघ्नकराणि ते रथेन प्रतिभादिष्ये तानि सर्वाणि राघव त्वत्कृतेन मया प्राप्तं रथचर्या कृतं सुखम् आशंसे त्वत्कृतेनाहं वनवासकृतं सुखम् प्रसीदेच्छामि ते रण्ये भवितुं प्रत्यनन्तरः प्रीत्या विहितमिच्छामि भव मे प्रत्यनन्तरः इमे पिचहया वीर यदि ते वनवासिनः परिचर्यां करिष्यन्ति प्राप्स्यन्ति परमां गतिं तव शुश्रूषणां मूर्ध्ना करिष्यामि वने वसन् अयोध्यां देवलोकं वा सर्वथा प्रजहाम्यहं न हि शक्या प्रवेष्टुं सा मया अयोध्या त्वया विना राजधानी महेन्द्रस्य यथा दुष्कृतकर्मणा नववासे क्षयं प्राप्ते ममैष हि मनोरथः यदनेन रथेनैव त्वां वहेयं पुरीं पुनः चतुर्दश हि वर्षाणि सहितस्य त्वया वने क्षणभूतानि यास्यन्ति क्षतसङ्ख्यान्ति याचान्यता धृत्यवत्सलं तिष्ठन्तं भर्तृपुत्रहर्गते पति भक्तं भृत्यं स्थितं स्थित्या नमा त्वं हातुमर्हसि एवं बहुविधं दीनं याचमानं पुनः पुनः रामो भृत्यानुकम्पीतु सुमन्त्रमिदमब्रवीत् जानामि परमां भक्तिम् अहं ते भर्तृवत्सल शृणु चापि यदर्थं त्वां प्रेषयामि पुरोमितः नगरीं त्वां गतं दृष्ट्वा जननी मे यवीयसि कैकेयी प्रत्ययं गच्छेदिति रामो वनं गतः विपरीते तुष्टिहीना वनवासं गते मयि राजानं नातिशङ्केत मिथ्यावादीति धार्मिकं एष मे प्रथमः कल्पो यदम्बा मे यविष्यसि भरतारक्षितं वृत्तं पुत्रराज्यमवाप्स्यते मम प्रियार्थं राज्ञश्च सुमन्त्रत्वं पुरीं व्रज सन्दिष्टाश्चापि यानर्थस् तांस्तान् ब्रूयांस्तथा तथा इत्युक्त्वा वचनं सूतं सान्त्वयित्वा पुनः पुनः गुहं वचनम् क्लीवो रामो हेतुमदब्रवीत् नेदानीं गुह योग्योऽयं वासो मे सजने वने अवश्यमाश्रमे वासः कर्तव्यस्तद्गतो विधिः सोऽहं गृहीत्वा नियमं तपस्विजनभूषणं हितकामः पितुर्भूयः सीताया लक्ष्मणस्य च जटाः कृत्वा गमिष्यामि न्यग्रोधक्षीरमानय तत्क्षीरं राजपुत्राय गुहक्षिप्रमुपाहर
लक्ष्मणस्यां यात्मनश्चैव रामस्तेनाकरोत् जटाः दीर्घबाहुर्नरव्याघ्रो जटिलत्वमधारयत् तौ तदा क्षीरसम्पन्नौ जटामण्डलधारिणौ अशोभेता मृषिसमौ भ्रातरौ रामलक्ष्मणौ ततो वैखानसं मार्गमास्थितस्सह लक्ष्मणः व्रतमादिष्ठवान् रामः सहायं गुहमब्रवीत् अप्रमत्तो बले कोशे दुर्गे जनपदे तथा भवेता गुहराज्यं हि दुरारक्षतमं मतं ततस्तं समनुज्ञाप्य गुहमिक्ष्वाकुनन्दनः जगामतूर्णमव्यग्र सुभार्यसह लक्ष्मणः स तु दृष्ट्वा नदीतीरे नावमिक्ष्वाकुनन्दनः तितिषु शीघ्रगां गङ्गामिदं वचनमब्रवीत् आरोह त्वं नरव्याघ्र स्थितां नावमिमां शनैः सीतां चारोपयान् वक्षं परिगृह्य मनस्विनीं सभ्रातुशासनं श्रुत्वा सर्वमप्रतिकूलयन् आरोप्य मैथिलीं पूर्वम् आरुरोहात्मवां वात्स्ततः अतारुरोह तेजस्वी स्वयं लक्ष्मण पूर्वजः ततो निषाधातिपतिर्गुहो ज्ञातीन चोदयत् राघवोऽपि महातेजा नावमारुह्यतां ततः ब्रह्मवत् क्षत्रवच्चैव जचापहितमात्मनः आचम्य च यशा यथा शास्त्रं नदीं तां सह सीतया प्रणमत् प्रतिसन्तुष्टो लक्ष्मणश्च महारथः अनुज्ञाय सुमन्त्रं च सबलं चैव तं गुहम् आस्थाय नावं रामस्तु चोदयामास नाविकान् ततस्तैश्चालिता नौका कर्णधारसमाहिता पयवेगा बिहता शीघ्रं सलिलमत्यगात् मध्यन्तु समनुप्राप्य भागीरथ्यास्त्वनिन्दिता वैदेही प्राञ्जलिर्भूत्वा तां नदीमिदमब्रवीत् पुत्रो दशरथस्यायं महाराजस्य धीमतः निदेशं पालयत्वेनं गङ्गे त्वदभिरक्षितः चतुर्दश हि वर्षाणि समग्रान्युष्यकानने भ्रात्रा सह मया चैव पुनः प्रत्यागमिप्यति ततस्त्वां देवी सुभगे क्षेमेण पुनरागता यक्षे प्रमुदिता गङ्गे सर्वकामसमृद्धिनी त्वं हि त्रिपतगे देवी ब्रह्मलोकं समक्षसे त्वं हि त्रिपतगे देवी ब्रह्मलोकं समक्षसे भार्या चोदति राजस्य लोकेऽस्मिन् सम्प्रदृश्यसे सा त्वां देवी नमस्यामि प्रशंसामि च शोभने प्राप्तराजे नरव्याघ्रे शिवेन पुनरागते गवां शतसहस्रं च ब्रह्मान्यन्नं च पेशलं ब्राह्मणेभ्यः प्रदास्यामि तव प्रियचिकीर्षया सुराघटसहस्रेण मांसभूतौ धनेन च यक्ष्ये त्वां प्रीयतां देवी पुरीं पुनरुपागता यानि त्वत्तीरवासीनि दैवतानि च सन्ति हि तानि सर्वाणि यक्ष्यामि तीर्थान्याययतनानि च पुनरेव महाबाहुर्मया भ्रात्रा च सङ्गतः अयोध्यां वनवासात्तु प्रविशत् वनघोनघे तथा सम्भाषमाना सा सीता गङ्गामनिन्दिता दक्षिणा दक्षिणं तीरं क्षिप्रमेवाभ्युपागमत् तीरं तु समनुप्राप्य नावं हित्वा नरषभः
प्रातिष्ठत सह भ्रात्रा वैदेह्या च परन्तपः अता ब्रवीन्महाबाहुः सुमित्रानन्दवर्धनं भवसंरक्षणार्थाय सजने विजनेऽपि वा अवश्यं रक्षणं कार्यं मद्विदैर्विजने वने अग्रतो गच्छ सौमित्रे सीता त्वामनुगच्छतु पृष्ठतोऽनुगमिष्यामि सीतां त्वां चानुपालयन् अन्योन्यस्य हि नो रक्षा कर्तव्या पुरुषर्षभ नहि तावद् अतिक्रांता सुकरा काचन क्रिया अद्य दुःखं तु वैदेही वनवासस्य वेत्स्यति प्रणष्ट जन संवादं क्षत्र राम विवर्जितं विषमं च प्रतापं च वनमद्य प्रवेक्ष्यति श्रुत्वा रामस्य वचनं प्रतस्थे लक्ष्मणोग्रतः अनन्तरं च सीताया राघवो रघुनन्दनः गतं तु गङ्गापरपारमाशु रामं सुमन्त्र सततं निरीक्ष्य अध्वप्रकाश द्विनिर्निवृत्तदृष्टिर्मुमोच बाष्पं व्यतितस्तपस्वी स लोकपाल प्रभावस्तीर्त्वा महात्मा वरदो महानदीं ततः समृद्धाञ्छुप सस्यमालिनः क्षणेन वत्सान् मुदितानुपागम तौ तत्र हत्वा चतुरो महामृगान् वराहमृष्यं पृषभं पृषतं महारुरुम् आदाय मेद्यं त्वरितं बुभुक्षितौ वासाय काले ययतुर् वनस्पतिम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्विपञ्चाशः सर्गः।